घ संस्कृतशिक्षणे परीक्षणविधानम्। संस्कृतशिक्षणे अद्यापि प्राचीनपद्धत्यामेव सर्वत्र शिक्षणं भवते। सम्प्रति विद्यापीठानां प्रभावेन उत्साहवन्तः अध्यापकाः नूतनशिक्षणपद्धतिम् आश्रित्य बोधनं कुर्वन्ति। संस्कृतशिक्षणे त्रयः महत्त्वपूर्णाः अंशाः सन्ति। ते यथा: 1. पाठ्यक्रमः, 2. शिक्षणविधिः, 3. मूल्याङ्कनम्। मूल्याङ्कनप्रक्रियायाः स्वरूपम् एवमस्ति। संस्कृतभाषायां छात्राणां परीक्षणाय प्राचीनकालादारभ्य निबन्धरूपप्रश्नानाम् अत्यधिकं प्रयोगः प्रदीयमानमासीत्। इदानीमपि विश्वविद्यालयेषु, महाविद्यालयेषु, विद्यालयेषु च निबन्धरूपप्रश्नाः सर्वेषां परीक्षायां भवेयुश्चेत् छात्राणां ज्ञानम् अंशतः परीक्ष्यमाणं भवति। निबन्धरूपप्रश्नाः 5 अङ्कानां कृते परिमिताः स्युः। अवशिष्टप्रश्नाः स्युः। निबन्धरूपप्रश्नाः सर्वे भवन्ति चेत् वक्ष्यमाणा दोषाः भवेयुः। 1. घण्टाद्वयं त्रयं वा अल्प एव समये सम्पूर्णपरीक्षितुं न शक्यते। 2. पूर्णपाठ्यक्रमस्याध्ययनावश्यकता नास्ति। 3. केवलम् उत्तीर्णताविषय एव मानदण्ड इव स्वीक्रियते। 4. एताः परीक्षाः केवलप्रमाणपत्रस्वीकरणाय एव ज्ञानार्जनविषये तु गौणं स्थानं प्रदीयते। 5. परीक्षाफलिते समागता अङ्का अपि विश्वसनीयतां न निरूपयन्ति। छात्राः अल्पान् प्रश्नान् चयनं कृत्वा तान् एव पठन्ति, किन्तु बहून् विषयान् न जानन्ति। 6. अङ्का अपि यथाचिन्तितं न आगच्छेयुः। 7. प्रश्नपत्राणि कदाचित् सुलभानि कठिनातिकठिनानि भवन्ति। 8. परीक्षापत्रमूल्याङ्कने अपि भिन्नता भवति। 9. एतासु परीक्षासु अर्थावगाहनं विना रटनप्रक्रियायाः कण्ठस्थीकरणस्य च प्रामुख्यं प्रदीयते। 1. वर्षपर्यन्तम् अध्ययनस्यावश्यकता नास्ति। 1. ये छात्राः अक्षराणि सुन्दरतया लिखन्ति तेषाम् अधिका अङ्का आगच्छन्ति। न मूल्याङ्कनस्योद्देश्यानि: 1. छात्रानुगुणं बुद्धिसङ्ख्यानुगुणं विभाजनं। 2. छात्राणाम् अभिरुचीनामनुगुणं वृत्तिग्रहणे पथप्रदर्शनं। 3. छात्राणां दैनन्दिने जीवने समागतानां समस्यानां परिष्कारोपायसूचनं। 4. छात्राणां सामर्थ्यानां बलहीनतानाम् अनुस्मरणम्। 5. मूल्याङ्कनाधारेण विविधभिः पाठशालाभिः सम्पादितानां प्रगतोत्तोलनम्। 6. अभिभावकेभ्यः प्रगतिपत्रद्वारा असकृत् प्रगतेः निवेदनम्। 7. नूतनशिक्षणपद्धतिम् अवलम्ब्य शिक्षणे अभिवृद्धिसम्पादनम्। 8. छात्रजीवनस्य प्रत्येकस्तरे परीक्षणं मापनञ्च। 9. विविधविद्यालयानां मध्ये तुलनाकरणम्। 1. मूल्याङ्कने लक्ष्यालक्ष्याणां परिशीलनम्, अपेक्षितं चेत् नूतनलक्ष्याणां योजनञ्च। 1. शिक्षणविधीनां समीकरणे, शिक्षास्तरस्य उन्नतीकरणे च मूल्याङ्कनं सहायकं भवति। च मूल्याङ्कनस्य प्रकाराः: मूल्याङ्कनं द्विविधं भवति: आन्तरिकमूल्याङ्कनं, बाह्यमूल्याङ्कनञ्च। 1. आन्तरिकमूल्याङ्कनं छात्रद्वारा शैक्षणिकसत्रे कृतानां सर्वेषां कार्याणां दैनिकगते विधीनाञ्च परीक्षणम् आन्तरिकमूल्याङ्कनं भवति। एतादृशं मूल्याङ्कनमत्युत्तमं भवति। आन्तरिकं मूल्याङ्कनं छात्राणां दैनिकप्रगतिं, गृहकार्य, विभिन्नसाहित्यिकेषु कार्यक्रमेषु प्रदर्शितं कौशलं, सामयिकपरीक्षाणां परिणामञ्चाश्रित्य भवेत्। 2. बाह्यमूल्याङ्कनं बाह्यमूल्याङ्कनं विद्यालयैः, शैक्षिकसंस्थाभिः, विश्वविद्यालयैश्च आयोजिता परीक्षाद्वारा भवति। एतासु परीक्षासु छात्रेभ्यः लिखितानामुत्तराणां, कृतस्य कार्यस्य चाधारेण अङ्कानां वितरणं क्रियते। 6. मूल्याङ्कनस्य साधनानि: 1. निबन्धरूपपरीक्षाः, 2. वस्तुनिष्ठपरीक्षाः, 3. मौखिकपरीक्षाः, क. अन्त्याक्षरीपरीक्षा, ख. शलाकापरीक्षा, 4. प्रश्नावली, 5. साक्षात्कार, 6. जीवनेतिहासविधे, 7. परिशीलनपट्टिकाः, 8. मापकपट्टिकाः, 9. निदानात्मकपरीक्षाः, 1. बुद्धिपरीक्षाः, 1. अभिरुचिपरीक्षाः, 1. आसक्तिपरीक्षाः, 1. प्रयोजनप्रविधयः, 1. सोशियोमेट्रिक मेथड एते। ज. लिखितनिबन्धरूपपरीक्षाः प्राचीनकालादारभ्य अद्य यावत् एताः परीक्षाः आयोज्यन्ते। इदानीमपि प्राथमिकस्तरादारभ्य उन्नतस्तरपर्यन्तम् उत्तीर्णताविषये एताः मूर्धन्यस्थानं निर्वहन्ति। स्नातक-स्नातकोत्तरस्तरे एताः प्रमुखं स्थानं निर्वहन्ति। अत्र नियमितप्रश्नानां कृते एव समाधानानि लेखनीयानि भवन्ति।
परीक्षा समये ये विषयाः स्मृतिपथे भवन्ति तानेव लिखेयुः छात्राः। अतः एताभिः परीक्षाभिः छात्राणां स्मरणशक्तिं परीक्षितुं शक्यते। सप्ताहानन्तरं, मासानन्तरं, मासत्रयानन्तरं, षण्मासानन्तरं, वत्सरानन्तरम् एताः परीक्षाः आयोजिताः भवन्ति। लिखितनिबन्धरूपपरीक्षायाः गुणाः। 1. विषयाः कण्ठगता भवेयुः। 2. स्मरणशक्तिः परीक्षिता भवेत्। 3. स्वीयान् भावान् स्वेच्छया प्रकटीकर्तुं शक्यते। 4. पाठ्यक्रमं पूर्णतया न अध्येतव्यम्। 5. आदितः आरभ्य अन्तपर्यन्तं पठनस्यावश्यकता नास्ति। 6. भाषितसंस्कृतस्य विकासो भवितुमर्हति। 7. अधीतानंशान् सर्वान् यथा कथं वा घण्टात्रये। 8. अल्पाङ्काः आगताश्चेत् पुनर्मूल्याङ्कने अधिकान् अङ्कान् सम्पादयितुं शक्यते। लिखितनिबन्धरूपपरीक्षायाः दोषाः। 1. छात्राः परीक्षार्थं सन्नद्धाः भवन्ति न तु ज्ञानार्जनाय। 2. प्राप्ताङ्काः योग्यतापूर्वकं न भवेयुः। 3. अङ्कप्राप्त्यर्थं कण्ठस्थीकरणाय एव प्रोत्साहः प्रदीयते। वस्तुनिष्ठपरीक्षाः। नूतनमूल्याङ्कनस्यानुगुणं वस्तुनिष्ठपरीक्षाणां कृते प्राथम्यं प्रदीयते। लक्ष्यात्मकपरीक्षासु एताः अन्तर्भवन्ते। एकैकस्य प्रश्नस्य पदेनैकेन वा वर्णेनैकेन वा समाधानं प्रदेयं भवति। वस्तुनिष्ठपरीक्षासु पाठ्यक्रमः पूर्णम् अधीतश्चेत् परीक्षायाम् उत्तीर्णाः भवितुमर्हन्ति छात्राः। एताः परीक्षाः विश्वसनीयाः सन्ति। प्रवेशपरीक्षासु अन्यान्यपरीक्षासु वस्तुनिष्ठप्रश्नाः भवन्ति। गतकालापेक्षया इदानीम् एतासां परीक्षाणां महन्महत्त्वमस्ति। अद्यतनेषु दिनेषु एताः परीक्षाः विश्वगतं शिक्षाक्षेत्रमेव शासन्ते। फलतः संस्कृतक्षेत्रे अपि निबन्धरूपप्रश्नैः साकं वस्तुनिष्ठप्रश्नाः एव सन्ति। वस्तुनिष्ठपरीक्षायाः प्रकाराः। 1. बहुसमाधानप्रश्नाः। 2. रिक्तस्थानपूरणम्। 3. सत्यासत्यनिर्णयः। 4. सत्यासत्यचिह्नयोः स्थापनम्। 5. योजयत्। 6. समीचीनार्थानां पर्यायवाचिशब्दानाम् अधोरेखाङ्कनम्। 7. पदेनैकेन समाधानप्रदानम्। 8. वचनान्तरे शब्दधातुरूपाणां लेखनम्। 9. सन्धत् विभाजत्। वस्तुनिष्ठपरीक्षायाः गुणाः। 1. एताभिः परीक्षाभिः फलितानि विश्वसनीयानि भवन्ति। 2. कण्ठस्थीकरणस्य प्राधान्यं न्यूनीकृतं भवेत्। 3. पाठ्यक्रमे विद्यमानान् सर्वान् अंशान्। 4. आभिः परीक्षाभिः छात्राः सक्रियाः भवेयुः। 5. लेखने क्लेशः न भवेत्। 6. अधीताः विषयाः चिरकालं यावत् मनसि स्थापयितुं शक्यन्ते। वस्तुनिष्ठपरीक्षायाः दोषाः। 1. सर्जनात्मकशक्तिः लुप्ता भवेत्। 2. शुद्धमशुद्धं वा ऊहाधारेण लिख्यन्ते चेत् काचन समीचीनानि तु समाधानानि एव भविष्यन्तीति धैर्यं भवन्ति। 3. सुलभतया इतरान् दृष्ट्वा। मौखिकपरीक्षाः। प्राचीनकालादारभ्य मौखिकपरीक्षाः प्रचाल्यन्ते अस्माकं देशे। वर्तमानकाले संस्कृतकक्षासु पाठप्रबन्धनसमये मौखिकप्रश्नाः पृष्यः भवन्ति। साक्षात्कारे उन्नतस्तरे शिक्षाचार्य विद्यावारिधे इत्यादिषु अध्ययनक्रमेषु एताः परीक्षा आयोज्यन्ते एव उत्तीर्णताविषये अपि एतासु सम्पादिता अङ्काः अपि परिगणिताः भवन्ति। आभिः परीक्षाभिः छात्राणां व्यक्तित्वं भाषणं कौशलं भावप्रकटनं विषयस्यागाधता उच्चारणनैपुण्यं च स्पष्टतया ज्ञातुं शक्यते। मये अन्त्याक्षरी शलाका परीक्षा तु मौखिकपरीक्षायाः एव रूपान्तरमस्ति। 1. अन्त्याक्षरी एका स्पर्धा कक्षायाम् अथवा पाठशालायां विद्यमानान् छात्रसमूहान् विभाजनं कृत्वा एयं स्पर्धा आयोजनीया। स्पर्धासमये पुस्तकानि नैव द्रष्टव्यानि। पूर्वमेव बहवः श्लोकाः छात्रैः कण्ठस्थीकरणीयाः। अन्त्याक्षरीस्पर्धायाः कृते वाङ्मये निपुणः निष्पक्षपातः बहुश्लोकज्ञानयुक्तः कश्चन विद्वदध्यापकः सञ्चालकः भवति। एषा अतिप्राचीनकालादारभ्य संस्कृतक्षेत्रे प्रचलते। इदानीमपि संस्कृतविद्यालयेषु महाविद्यालयेषु विश्वविद्यालयेषु च प्रचलत्येव। एषा स्पर्धा न केवलं छात्राणाम् अपि तु अध्यापकानां विदुपाञ्च कृते रमणीया हृदयङ्गमा मनोहरा उत्प्रेरकाः च भवितुमर्हते। 2. शलाकापरीक्षा एषा परीक्षा अपि मौखिकान्तर्गता एव। शलाका नाम कश्चन लघुकाष्ठखण्डः। ईदृशं लघुकाष्ठखण्डं यदृच्छया पुस्तके एकस्मिन् पृष्ठे स्थाप्यते। यस्मिन् पृष्ठे सः काष्ठखण्डः स्थाप्यते तस्मिन् पृष्ठे यदस्ति तत् पुस्तकम् अदृष्ट्वैव वक्तव्यम्। एषा एका सञ्चालनात्मकपरीक्षा।
प्राक्तनकाले एषा संस्थानेषु आयोज्यमाना आसीत्। एषा परीक्षा प्रतिष्ठात्मिका। क अपि छात्रः विद्वान् वा यस्मिन् विषये शास्त्रे च निष्णातः भवति तस्य तस्मिन् विषये परीक्षा देयमाना आसीत्। उदाहरणतया व्याकरणे, साहित्ये, न्याय, वेदान्ते वा यस्मिन् परिनिष्ठितो भवति तत् सम्बद्धिनि शास्त्रे ये लक्षणग्रन्थाः निर्दिष्टयः भवन्ति तेषु परीक्षा भवति। महाभाष्यम् इति ग्रन्थं स्वीकृत्य तस्मिन् ग्रन्थे यत्र कुत्रापि यस्मिन् कस्मिन्नपि पृष्ठे शलाकां स्थापयित्वा मौखिकपरीक्षा निर्वहणीया। अनन्तरं तस्मिन् पृष्ठे किं सूत्रमस्ति, सूत्रसङ्ख्या का, सूत्रस्था अनुवृत्तिः का, सूत्रार्थः कः, सूत्रव्याख्यानं कथं करणीयं, सूत्रे विद्यमानाः विशेषाः के, पृष्ठसङ्ख्याः काः इत्यादयः सर्वे परीक्षिताः भवन्ति। ग्रन्थस्यादिम पृष्ठादारभ्यान्तिमं पृष्ठं यावत् पदं पदं प्रत्यक्षरं प्रतिवाक्यं च प्रतिश्रेणी च परीक्षिता भवेत्। मौखिकपरीक्षासु विद्यमानाः गुणाः। 1. भाषणे स्थैर्यधैर्यं च सम्पादयितुं शक्यते। 2. सभाकम्पं दूरीकर्तुं शक्यते। 3. सभासु वेदिकासु च अव्याहतं सम्भाषणं कर्तुं शक्यते। 4. उन्नतस्तरे एताः परीक्षाः लाभदायकाः भवन्ति। मौखिकपरीक्षासु विद्यमानाः दोषाः। 1. भाषणे कदाचित् सहजसमाजप्रभावकारणेन यथार्थं वक्तुं समर्थो न भवति। 2. अधीतं सर्वं मौखिकपरीक्षासमये एव परीक्षितुं न शक्यते।